पादुकाभ्यां नमो नमस्ते गुरुपादुकाभ्यां कवित्वमालाशिखाकराभ्यां सौभाग्यदामाकुलमालिकाभ्यां दूरीकृतानं विपत्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां लताययो शिवनितां समेयो कदाचिवाशदरिद्रवल्या मोता च वाचस्पतिकाभिजाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां ललितनिदाशकदावृताभ्यां नानाविमोहाविनिवादिताभ्यां समर्प्यनाभीष्टमतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कृपाली मौली भजरत्नकान्ते सरिद्धिराज जगन्यकाभ्यां नृपतत्पदाभ्यां गतलोकवन्ते नमो नमः श्री गुरुपादुकाभ्यां नानान्धकारार्कपरम्पराभ्यां कामत्रयायेन्द्रखगेश्वराभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां क्षमादिशक्तप्रदवैभवाभ्यां समाधिदानप्रसदैषिणाभ्यां प्रभातमाद्रीस्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां स्वार्थपराणामजिनेश्वराभ्यां स्वाहासहायक्षदुरन्धराभ्यां स्वाङ्कारभावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्पध्वजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां मोदप्रदाभ्यां मृगमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां हरि ओम स्वामी जी का पादुक से प्रारंभ होते हैं गुरु गारी యొక్క నాదాన్ని ఈ కృష్ణుడి పాత్ర ఓం గురు బ్రహ్మ గురు విష్ణు గురుదేవో మహేశ్వరః గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః ఓం మండలాకారం వ్యాప్తం యేన చరాచరం తత్పదం దర్శితం యేన తస్మై శ్రీ గురవే నమః అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः
चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः सर्वश्रुतिशिरोरत्नविराजितपदाम्बुजः वेदाम्बुजः सूर्यो यतस्मै श्रीगुरवे नमः चैतन्यश्चाश्वतश्चान्तो व्योमातीतो निरञ्जनः बिन्दुनाथकलापेन तस्मै श्रीगुरवे नमः ज्ञानशक्तिसमारूढः तत्त्वमाला विभाषितः भुक्तिमुक्तिप्रदाता तस्मै श्रीगुरवे नमः अनेकजन्मसम्प्राप्त कर्मबन्धविनाशिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः शोषणं भवसिन्धोश्च ज्ञानं कारुण्यसम्मयः गुरोः कालोदनं सम्यक् तस्मै श्रीगुरवे नमः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः अन्नादस्ति जगन्नाथ मद्गुरुः श्रीजगद्गुरुः आत्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः गुरुरादिष्ट गुरुः परमदैवतं गुरुः परतरं नास्ति तस्मै श्रीगुरवे नमः ॐ महानन्दं परमसुखं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वजयसाक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। त्वमेव माता च पिता त्वमेव बन्धुश्च त्वमेव द्रविणं त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव।